सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। नारायणी नमोस्तुते। श्री गणेश शारदा गुरुभ्यो नमः। श्री देवी महात्म्ये एकादशोऽध्यायः। नारायणी स्तुति। ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्राः सुरा वह्नि पुरोगमास्ताम् कात्यायनीं तुष्टुहुरिष्टलाभात् विकासि वक्त्राब्ज विकासिताशा देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगदोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगदस्त्वमेका महीस्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयैतद् अप्यायते कृष्णमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्दवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतद् का ते स्तुतिः स्तव्यपरा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये काव भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तुते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोस्तुते हंसयुक्तविमानस्थे ब्रह्माणी रूपधारिणी कौशाम्भच्छरिगे देवी नारायणि नमोस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायणि नमोस्तुते शङ्खचक्रगदाशार्ङ्गगृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोस्तुते
गृहीतोऽग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणि नमोऽस्तु ते शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तु ते दंष्ट्राकराळवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तु ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महामाये नारायणि नमोऽस्तु ते मेधे सरस्वति वरे भूरिवाभ्यवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पादुन्न सर्वभूतेभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकराळमत्युग्रम् अशेषासुरसूदनं त्रिशूलं पादु नो भीते भद्रकाळि नमोऽस्तु ते हिनस्ति दैत्यतेजांसि स्वनेन पूजया जगत् सा खण्डा पादु नो देवी पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्गचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नतापयम् रोगानशेषानपहंसि तुष्टा दुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति एतत्कृतं यत्तदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तद् प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेषु आद्येषु वाक्येषु च का त्वदन्या मम त्वगर्तेरि महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविषाश्च नागा यत्र रयोदस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयो ये त्वयि भक्तिनम्रा देवि प्रसीद परिपालय नोरिभीते नित्यं यथा सुरवधादधुनैव विहद्य पापानि सर्वजगतां प्रशमं नयाशु उत्पादपागजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणी त्रैलोक्यवासिनामीडे लोकानां वरदा भव श्रीदेवी उवाच वरदाहं सुरगणा वरं यं मनस्वेच्छथ तं वृणुध्वं प्रयच्छामि जगदामुपकारकम् देवा औचु सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् असमद्वैरिविनाशनम् श्रीदेवी उवाच
वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्याम् उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमा ततो मां देवताः स्वर्गे मर्त्यलोके च मानवा स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्याम् अनावृष्ट्यामनम्भसि मुनिभिः संस्मृता भूमौ सम्भविष्याम्ययोनिजा ततः शतेन नेत्राणाम् निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति माम् तदोऽहमखिलम् लोकम् आत्मदेहसमुद्भवैः हरिष्यामि सुराः शाकैः आवृष्टे प्राणधारकैः शाकम्भरीति विख्यातिम् तदा यास्याम्यहम् भुवि तत्रैव च वधिष्यामि दुर्गमाख्यम् महासुरम् दुर्गादेवीति विख्यातम् तन्मे नाम भविष्यति पुनश्चाहम् यदा भीमम् रूपम् कृत्वा हिमाचले रक्षांसि अक्षयिष्यामि मुनीनाम् त्राणकारणात् तदा माम् मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातम् तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधाम् करिष्यति तदाहम् भ्रामरम् रूपम् कृत्वा संख्येय षट्पदम् त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीति च माम् लोकाः तदा स्तोष्यन्ति सर्वदा इत्थम् यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहम् करिष्याम्यरि संशयम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये नारायणी स्तुतिर्नाम एकादशोऽध्यायः। ॐ श्री